कुत्र भाष्यते संस्कृतम्? प्रायः जनैः सह। अस्तु, इतोपि मम प्रश्नम् इतोपि स्पष्टं भवान् वदतु। मनोगतभावानां न तत्तु आगतं, परिभाषा तु आगता। संस्कृतं कुत्र कुत्र भाष्यते तद्विषये पृच्छन् अस्मि। अहं वदामि, अस्माकं गृहेषु यदा पूजा भवति तदानीं पण्डितजी आगत्य वदति संस्कृतं, तथैव अस्ति खलु? ओम गणानान्त्वा गणपतिगुं हवामहे, प्रियाणान्त्वा प्रियपतिगुं हवामहे, निधिनान्त्वा निधिपतिगुं हवामहे। वयं संस्कृतशिक्षकाः बहुवारं श्रुतवन्तः, किन्तु अस्य मन्त्रस्य अर्थः कः इति वयमपि नावगन्तुं शक्नुमः। इतोपि अधिकं वदामि चेत् यः पंडितजी आगत्य एतस्य मन्त्रस्य वाचनं करोति सोऽपि न जानाति एतस्य अर्थः कः, न जानाति प्रायः। कारणं किम्? अस्माकं पुरतः संस्कृतं विषयत्वेन उपस्थापितम् आसीत्, संस्कृतं भाषात्वेन नोपस्थापितं। तेन कारणेन संस्कृतस्य भाषिकस्वरूपं प्रायः न दृश्यते एव। इदानीं बालानां सर्वाधिककालः कुत्र गच्छति? विद्यालयानन्तरं दूरभाषायन्त्रे एव प्रायः ते भवन्ति। अत्र कुत्रापि तथा अवसराः सन्ति वा संस्कृतं श्रोतुं? सन्ति चेत् वदन्तु। अस्माकं कृते कदाचित् स्युः, वयम् अन्विष्य कुत्र कुत्र संस्कृतवार्ताः भवन्ति, किन्तु छात्राणां रुचिविषयः भवति गेमिंग, सोशल मीडिया। तत्र प्रायः तथा अवसराः न भवन्ति एव। ततोपि अधिकं तस्य कालः भवति क्रीडाङ्गणे, मित्रमण्डल्यां। तत्र संस्कृतं श्रोतुम् अवसराः भवन्ति वा? न भवन्ति। आपणेषु न भवन्ति, रेलयानेषु, वायुयानेषु, बसयानेषु, मॉल्स मध्ये कुत्र भवन्ति चेत् कक्षायां भवन्ति। सम्यक्, अस्तु। तर्हि कक्षायां यदि अवसराः भवन्ति चेत् अस्माकं कृते संस्कृतजनानां कृते कति कक्षाः भवन्ति सप्ताहे? 4 चिन्तयामः। एकस्याः कक्षायाः कालावधिः कथं भवति? 35 भवतु न 35 इत्युक्ते 5 निमेषाः तु आगच्छामः, नमो नमः, सुप्रभातं, गुड मॉर्निंग तथा कुर्मः, पुनः उपस्थितिविषयकं चिन्तनं कुर्मः। तो आहत्य 30 निमेषाः अस्माकं हस्ते भवन्ति। 30 निमेषेषु कति निमेषकालं वयं संस्कृतं श्रावयामः, वदामः? चिन्ता नास्ति, न श्रावयामः चेदपि स्पष्टं वदामः, न श्रावयामः। तदेव कारणमस्ति संस्कृतं भाषास्वरूपे इदानीं न दृश्यते समाजे। संस्कृतं विषयः अस्ति, किन्तु ततः पूर्वं संस्कृतं भाषा अस्ति। भाषिकस्वरूपं यदि संस्कृतस्य रक्षितं भवति चेत् बालाः इतोपि उत्तमाः भवितुं शक्नुवन्ति। संस्कृतेन यस्य बालकस्य चिन्तनं भवति सः विषयमपि सम्यक्तया अवगच्छति, तस्य आशयमपि सम्यक्तया अवगच्छति। पुनः संस्कृतं साइंटिफिक लैंग्वेज अस्ति। संस्कृतस्य उच्चारणं ये कुर्वन्ति तेषां तथा अभ्यासः भवति। मुखस्य उच्चारणस्थानानां तथा अभ्यासः भवति। सः कदापि उच्चारणदृष्ट्या रुग्णः न भवति। संस्कृत संभाषणेन येषां कष्टमस्ति जनानाम् उच्चारणे, तेषामपि स्पीच थेरेपी संस्कृत संभाषणेन कार्यते। तो एतत् कस्य दायित्वं? वयं संस्कृतं वदामः, वयं संस्कृतं श्रावयामः, अस्माकं दायित्वं खलु। किन्तु इदानीं यावत् अस्माकं तथा अभ्यासः न जातः, आवश्यकता एव नानुभूता, अतः वयं न कर्तुं शक्नुमः। किन्तु अग्रे यदि चिन्त्यते चेत् कर्तुं शक्नुमः खलु, कर्तुं शक्नुमः न वा? अत्र उत्तरभारते एका प्रसिद्धा लोकोक्तिः अस्ति, रोता रोता जाए और मरे की खबर लाए। कर्तुं शक्नुमः, तथा वदामः चेत् न भविष्यति।
कर्तुं शक्नुमः। तथा वदन्ति चेत् उत्तमं भवितुं शक्नोति। एतत् सर्वम् अस्मदधीनमेव अस्ति। सर्वकारः किं करोति किं न करोति सः विषयः भिन्नः, किन्तु वयं किं कर्तुं शक्नुमः संस्कृतनिमित्तं, संस्कृतवातावरणनिमित्तं, संस्कृतसम्भाषणनिमित्तं किं कर्तुं शक्यते तद् अस्मदधीनम् अस्ति। विद्यालये अस्माकमेव साम्राज्यं भवति, कक्षायाम् अस्माकमेव साम्राज्यं भवति। तथा चिन्तनम् अस्माभिः करणीयं। संस्कृतं संस्कृतमाध्यमेन, संस्कृतं भाषात्वेन, तथा यदि वयं चिन्तयामः चेत् उत्तमं कर्तुं शक्नुमः। अस्तु, इतोपि एकः प्रश्नः। भवतां विद्यालये ये बालाः भवन्ति ते साक्षात् संस्कृतं पठामि इति रुचिमन्तः भवन्ति वा? सर्वे बालाः दशमी अनन्तरमपि संस्कृतं पठामि तादृशाः बालाः भवन्ति वा? किमर्थं? संस्कृतं तो वैज्ञानिकी भाषा अस्ति, संस्कृतं तो देवभाषा अस्ति, संस्कृतं तो अस्माकं प्राचीनतमा भाषा अस्ति, शास्त्राणां भाषा अस्ति चेत् छात्राः किमर्थं न वदन्ति अहं संस्कृतं पठामि इति? भवन्तः वदन्तु, भवन्तः तत् अनुभूतवन्तः सन्ति, कारणं किम् इति भवन्तः सम्यक् जानन्ति। भवन्तः एषः विषयः आगच्छति। संस्कृते व्यवसायावसराः न्यूनाः सन्ति, तथैव खलु? पुनः अभिभावकाः अपि न प्रेषयन्ति स्वबालान् संस्कृतं पठितुं। मित्राणि, अस्माकम् उपरि संस्कृतं नष्टं भवेत्, संस्कृतं भ्रष्टं भवेत्, संस्कृतं समाजात् बहिः गच्छेत्, तदर्थं कुचक्रं चालितमस्ति। कुचक्रं चालितमस्ति, तस्य प्रमाणसहितम् उपस्थापनम् अहम् अत्र करिष्यामि। अस्माकम् उपरि ठप्पात्रयं स्थापितं। संस्कृतं जटिलं, सम्यक् खलु? अस्ति न वा? जनाः वदन्ति न संस्कृतं जटिलम्। अस्तु, अत्र कन्नड भाषां के जानन्ति? कन्नड भाषा भाषिणः के सन्ति? एकः। तेलुगु भाषा भाषिणः के सन्ति? एकः। मलयालम भाषा भाषिणः के सन्ति? न कोऽपि अस्ति। अत्र यदि अहं मलयालम भाषायाम् अत्र भाषणं करोमि, अवगन्तुं शक्यते वा? तो मलयालम भाषा कठिनं वा सरलं वा? तदेव अस्ति। या भाषा अस्माकं व्यवहारे नास्ति सा भाषा कठिना इति वक्तुं शक्नुमः, किन्तु अन्यस्याः कस्याः अपि भाषायाः विषये तथा प्रसिद्धिः न जाता। एषा भाषा कठिना, एषा भाषा जटिला। संस्कृतं तु समग्र भारते चलति, कन्नड भाषा केवलं कर्णाटके चलति। कन्नड विषये तथा दुराग्रहः न प्रसारितः, मलयालम विषये तथा दुराग्रहः न प्रसारितः, तेलुगु विषये तथा प्रचारः न कृतः, केवलं संस्कृत विषये दुष्प्रचारः कृतः। संस्कृतं जटिलम्। इदानीं महोदयः आगत्य अत्र कन्नड भाषां वदति, वयम् एकमपि वाक्यं नावगन्तुं शक्नुमः। मम ग्यारंटी अस्ति, अत्र विज्ञान शिक्षकः आगत्य अत्र उपविशेत्, 1 घण्टा पर्यन्तं शृणुयात्, अनन्तरं सः वक्तुं न शक्नोति, किन्तु किम् उक्तं तद्विषये तस्य ज्ञानं भविष्यति। संस्कृतं तथा सरलम् अस्ति, संस्कृतं जटिलं नास्ति, किन्तु समाजस्य एनां धारणां कः मार्जयिष्यति? अस्माकं दायित्वम् एनां धारणां डिलीट कुर्मः समाजात्। एतत् दायित्वम् अस्माकं दायित्वम् अस्ति। द्वितीयं ठप्पा अस्माकम् उपरि अस्ति, संस्कृतं पंडितानां भाषा। पंडितानां भाषा यदि तथा उच्यते चेत समस्या नास्ति। पंडा बुद्धिर्यस्य, विद्वान विदुषां भाषा, तत्र समस्या नास्ति। किन्तु अत्र पंडितानां भाषा इत्युक्ते भिन्नार्थे प्रयोगः क्रियते, केवलं ब्राह्मणानां भाषा। तथैव अस्ति खलु? तथैव वदन्ति जनाः। अहमस्मि यादवः, मम भाषा संस्कृत भाषा अस्ति,
तादृशाः सहस्रशः जनाः मम परिचिताः सन्ति, ये ब्राह्मणाः न सन्ति, तेषां भाषा संस्कृत भाषा अस्ति। तर्हि किमर्थं तथा कुचक्रं चालितं? ब्राह्मणानां भाषा केवलं ब्राह्मणाः वदन्ति, ब्राह्मणाः वदेयुः। संस्कृतं नाशयितुम् एतत् कुचक्रं चालितम् अस्ति। तस्य कुचक्रस्य शमनं केन करिष्यते? अहं करिष्यामि, एतत् मम दायित्वं, तथा अस्माभिः चिन्तनीयं। वयं संस्कृत शिक्षकाः, एतत् दायित्वम् अस्माकम् अस्ति, एतत् चिन्तनम् अस्माभिः करणीयम्। अन्यः कोऽपि आगत्य एतत् चिन्तनं न करिष्यति एव। तृतीयं ठप्पा अस्ति अस्माकम् उपरि, यथा महोदय उक्तवान्, संस्कृते व्यवसाय अवसराः न्यूनाः सन्ति। तथैव अस्ति खलु ठप्पा? चिन्ता नास्ति। एकं प्रश्नं प्रष्टुम् इच्छामि मित्राणि। यत्र टेक्निकल पदं भवति, यथा चिकित्सकः तदर्थं MBBS आवश्यकी, इंजीनियर तदर्थं IIT अथवा इंजीनियरिंग आवश्यकी। तद विहाय, तद अतिरिक्तं भारते यत्र कुत्रापि सामान्य पदानां विज्ञापनं भवति, कुत्र कुत्र विज्ञापने तथा लिखितं भवति संस्कृत जनानां प्रवेशः निषिद्धः। एकवारं वदन्तु भवन्तः। तर्हि संस्कृते व्यवसायावसराः न्यूनाः इति कुचक्रं किमर्थं चालितम्? इतिहासे व्यवसायावसराः न्यूनाः किमर्थं नोक्तम्? गणिते व्यवसायावसराः न्यूनाः किमर्थं नोक्तम्? विज्ञाने व्यवसायावसराः न्यूनाः किमर्थं नोक्तम्? केवलं संस्कृते व्यवसायावसराः न्यूनाः एतदर्थमोक्तं, संस्कृतं समाजात् बहिः गच्छेत्, संस्कृतं नष्टं भवेत्, तदर्थं दुष्टैः कुचक्रं चालितमस्ति। एतत् परिमार्जनस्य दायित्वमपि अस्माकमेव अस्ति मित्राणि। वयमेव कर्तुं सक्षमाः, अन्यः कोऽपि कर्तुं नागमिष्यति। एतत् दायित्वम् अस्माकमेव। इदानीम् उदाहरणं वदामि, किन्तु एतद् विषये अस्माभिः जागरूकैः भाव्यम्। अस्माकं जागरूकता स्यात्, अस्माकं ज्ञानं स्यात्, अस्माकं स्पष्टता स्यात्। मम मातरं यदि कोऽपि अपशब्दं वदति चेत् तस्य ग्रीवाम् एवं गृह्णामि अहम्। एवं गृह्णामि, किमर्थम् अपशब्दम् उक्तवान् अस्ति? कारणं सा मम माता अस्ति, एतदर्थं मम क्रोधः आगच्छति। मित्राणि, संस्कृतमपि अस्माकं माता अस्ति, सर्वासां भाषाणां जननी अस्ति, भारतस्य गौरवभूतम् अस्ति। एषा अस्माकं परिवारं चालयन्ती अस्ति। संस्कृतबलेनैव अस्माकं परिवारः चलति। यदि इदानीम् एकमासं यावत् सर्वकारेण वेतनं न दीयते चेत् मम परिवारस्य कीदृशी स्थितिः भविष्यति इति अहं जानामि। मम परिवारः रक्षितः वर्तते, मम परिवारे सौविध्यम् अस्ति, मम पुत्रपुत्र्यः सम्यक्तया पठन्तः सन्ति। तस्य कारणमस्ति संस्कृतम्। यतोहि संस्कृतस्य वेतनम् अहं प्राप्नोमि। तो एतत् दायित्वं मम दायित्वम्। एतेषां विषये ये विषयाः समाजे इदानीं कुचक्रपूर्णं रूपेण चालिताः वर्तन्ते, तेषां निष्कासनम् अनुसन्धानपूर्वकम् अस्माभिः सर्वैः संस्कृतशिक्षकैः करणीयं भवेत्। इदानीं महोदयः यथा उक्तवान्, व्यवसाय अवसराः न सन्ति। संस्कृतं स्कोरिंग सब्जेक्ट इति के अङ्गीकुर्वन्ति? अहं करोमि, समाजजनाः अपि अङ्गीकुर्वन्ति। संस्कृतं स्कोरिंग सब्जेक्ट अस्ति, समाजजनाः अपि अङ्गीकुर्वन्ति। यदि संस्कृत विषयं स्वीकृत्य कोऽपि बालकः IAS परीक्षां लिखति चेत् तस्य चयने सौविध्यं भवति। सः सरलतया IAS भवितुं शक्नोति अन्य विषयाणाम् अपेक्षया। तादृशाः शताधिक IAS मम परिचिताः सन्ति, संस्कृत विषयं पठित्वा IAS परीक्षाम् उत्तीर्णवन्तः। अस्माकमपि सर्वेषां तथा ज्ञानं भवेत्। कोऽपि वदति किमर्थं मम पुत्रः संस्कृतं पठेत्, तदा वयं गर्वेण वक्तुं शक्नुमः संस्कृतं IAS भवितुं संस्कृतं पठनीयम्।
भारतस्य प्रधानमंत्री कार्यालये सेक्रेटरी अस्ति सचिवः अस्ति राजेश साहू सेक्रेटरी अस्ति साहित्य शास्त्रं पठित्वा केंद्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरे साहित्य शास्त्रम् अधीतवान् IAS परीक्षां लिखितवान् इदानीं प्रधानमंत्री कार्यालये सेक्रेटरी अस्ति संस्कृतजनः किन्तु अस्माकं ज्ञानमेव नास्ति यदि अस्माकं अनुसंधानं नास्ति अस्माकं ज्ञानं नास्ति चेत् विषयं वयं समाजस्य पुरतः उपस्थापयितुमेव न शक्नुमः एषा एव अस्माकं समस्या अस्ति वयं चिन्तयामः अन्यथा न चिन्तयन्तु किन्तु प्रायः अस्माकं चिन्तनं एवं भवति मम दायित्वम् 8 2 यावत् मम दायित्वं कक्षा शिक्षणमेव मम दायित्वं छात्राणाम् उत्तरपुस्तिकानां मूल्यांकनं करणमेव मम दायित्वं प्रश्नपत्र निर्माणमेव एतत्तु अस्माकं दायित्वम् अस्ति एव तस्य तु वयं वेतनं प्राप्नुमः किन्तु मित्राणि संस्कृतस्य कीदृशी स्थितिः इदानीं समाजे अस्ति तदपि अस्माभिः अवगन्तव्यम् तदपि अस्माकं दायित्वम् जिस घर के अंदर ज्यादा बदहाली होती है ज्यादा अंधेरा होता है उस घर के चिरागों को ज्यादा जलना पड़ता है